गणेशाय नमः। ओम श्री परमात्मने नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरश्चानन्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्वनाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयं नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् सुवन्नमशंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चन्नरः सदा। परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमय्यः परायणं। पवित्राणां पवित्रयो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्यक्तिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनां ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनि छन्दोमनुष्टुप् तथा छन्दो भगवान् देवकीसुतः। ॐ नमो भगवते वासुदेवाय। विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान् तन्नमामि पुरुषोत्तमम्। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरजानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ नमो भगवते वासुदेवाय। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमागति। अव्ययः पुरुषः साक्षी क्षत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वशर्वशिवस्तानुर्भूतादिर्निरव्ययः शम्भो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादितनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभु
विश्वकर्मा मनुस्पष्टास्तविष्टस्तविरो ध्रुवः अग्राय शाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभुतत्सिककुब्धाम पवित्रं मङ्गलं परम् ईशानप्राणप्राणो ज्येष्ठश्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अहं संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धः सिद्धिः सर्वादिरच्युतः ऋषा कपिरमे आत्मा सर्वयोग विनिश्रुतः वसुमना सत्य समात्मा संमितस्तमः अमोघ पुण्डरीकाक्षो ऋषकर्मा ऋषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिशुचिष्टवाः अमृतः शाश्वतस्तानुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघस्तु चिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यसरा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मे आत्मा महादृक् महेश्वासो मयि भरता श्रीनिवाससाङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपा पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधिः अग्रनिर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्भ्रमर्दनः असवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृत्सुषिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः ऋषायिऋषो विष्णुर्ऋषपर्वा ऋषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपशिपिविष्टप्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुशरविन्दुसुरेश्वरः औषधं जगतस्तेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नः कामः कामकृत्कान्तः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृष्टो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टश्रेष्ठः शिखण्डी नहुषोरुषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः
अशोकस्तारणस्तारशूरशौर्यजनेश्वरः अनुकूलश्चतावर्तवद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महर्षिरुद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञः हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरोहितो मार्गो हेतुर्दामोदरः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः परर्दि परमस्पष्ट तुष्टः पृष्ठः सुभेक्षण रामो विरामो विरजो मार्गो नियो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदप्रणवप्रुतु हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षरः ऋतुसुदर्शनकालो परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावदस्ताणुप्रमाणं बीजमव्ययम् अर्थो महाकोशो महाभोगो महाधनः अनिर्विघ्नस्तविष्टो भूर्धर्मयुको महामखः नक्षत्रणेमि नक्षत्रे क्षमक्षाम समीहनः यज्ञयुजो भेजश्च क्रतुसत्रं सताङ्गति सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरतसुमुखसूक्ष्मसुघोषत्पदसुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारण स्वापनस्वशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनीश्वरः धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तीवि सत्त्वस्तं सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवभृद्गुरु उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभुद्भोक्ता कपीन्द्रो भुविदक्षिणः सोमपो मृतपः सोमः पुरुजित्पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशारः सात्वतां पति जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदतिशयोऽन्तकः अजो महारस्वभावयोजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्म त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दसुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितकृष्ण दृढसङ्कर्षणोचितः वरुणो वारुणो रुक्ष पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यसहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुरदारुणो रविनप्रः दिविसृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगस्साम निर्वाणं भेषजं विशक् सन्न्यासकृष्णमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिरस्रष्टा कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः निर्वर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीवतांवरः श्रीधश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमाल्लोकत्रयाश्रयः स्वक्षसंगशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः
उदीर्णः सर्वतश्चक्षुरणीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतप्रद्युम्नो मितविक्रमः कालनेमिनः वीरशौरीशूरजनेश्वरः लोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपुरयिता पुण्यकीर्तिरणामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवाससुयाम्नः भूतावासो वासुदेवः सर्वासु नीलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एकोनैकस्तव किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो भृताशीरचलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो ऋषो दुतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगस्तुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गे जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्वपीश्वरः महारुदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्य पावनो नीलः अमृताशो मृतवपः सर्वज्ञः सर्वतोमुखः सुलभः सुरतश्चिदः शत्रुतापणः जगृधोदुम्बरो शश्वश्चानुरान्ध्रशोधनः सहस्रार्चिः सप्तजीवः सप्तवेदा सप्तवाहनः अमृतिरनघो चिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कुशलशूलो गुणभृन्निर्गुणो महान् अदुतस्वदुतस्वास्य प्राङ्वंशो वंशवर्धनः धारभृत्कथितो योगी योगिशः आश्रमश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसः नियन्ता नियमो यमः सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियाघोरः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिरुचिर्भुद्भुविभुः रविर्विरोचनः सूर्यः सविता रविलोचना अनन्तो हूतबुद्भोक्ता सुपदो नैकजोग्रजः अनिर्विन्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलव्ययः स्वस्तिदः स्वस्तिकृत्स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः रौद्रकुण्डली चक्री विक्रमविरजितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः
अक्रूरप्येषलो दक्षो दक्षिणक्षमिणां वरः विद्वत्तमो वीतभयपुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणसन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयावः चतुरस्रो गभीरात्मा विदिशो यादिशो दिशः अनादिर्भुर्भो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः अधारनिलयो धाता पुष्पः सप्रजागरः ऊर्ध्वगः सत्पथाचार प्राणद प्रणवप्रणः प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादैव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनस्रष्टाशितिशः पापनाशनः शङ्खभृन्नन्दकी चक्रीशारं नन्वा गदाधरः